भगवते वासुदेवाय। अथ पंचमोऽध्यायः। ऋषभ उवाच। नायं देहो देहभाजाम्रलोके कष्टान् कामानर्हति बिड्भुजां ये। तपो दिव्यं पुत्रिकायेन सत्त्वं शुध्येद यस्माद् ब्रह्म सौख्यं त्वनन्तं। महस्सेवां द्वारमाहुर्विमुक्तिस्तमोद्वारं योषितां सङ्गसङ्गं। महान्तस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदः साधवो ये वामयेषे कृतसौहृदार्था जनेषु देहं भरवार्तिकेषु। ग्रहेषु जायात्मजरातिमत्सु न प्रीतियुक्ता यावदर्थाश्च लोके। नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रियप्रीतये आप्रणोति। न साधु मन्ये यत् आत्मनोऽयम् असन्नपि क्लेशद आसदेहः। पराभवस्तावद्बोधजातो यावन्न जिज्ञासत आत्मतत्त्वं। यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः। एवं मनः कर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपधीयमाने। प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावत्। यदा न पश्यत्य यथा गुणेहां स्वार्थे प्रमत्तः सहसा विपश्चित्। गतस्मृतिर्विन्दति तत्र तापा नासाद्यमैथुन्यमगारमज्ञः। पुंसा स्त्रिया मिथुनी भावमेतं तयोर्मिथो हृदय ग्रन्थिबाहो। अतो गृहच्छिद्रसुताप्तवित्तै जनस्य मोहोऽयमहं ममेति। यदा मनो हृदय ग्रन्थिरस्य कर्मानुबद्धो दृढ आश्रथेत तदा जनः सम्परिवर्तते स्मात् मुक्तः परं यात्यतिहाय हेतुम्। हंसे गुरो मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च। सर्वत्र जन्तुर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या। मत्कर्मभिर्मत्कथया च नित्यं मद्देव संगात् गुणकीर्तनान्मे। निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः। अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्मा विजयेन सद्यक्। सच्छ्रद्धया ब्रह्मचर्येण शश्वत् असम्प्रमादेन यमेन वाचाम्। सर्वत्र मद्भाव विचक्षणेन ज्ञानेन विज्ञान विराजितेन। योगेन धृत्युदयं सत्ययुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यं। कर्माशयं हृदय ग्रन्थिबन्धे मविद्यया साधितमप्रमत्तः। अनेन योगेन यथोपदेशं सम्यग् व्यपोह्यो परमेत योगात्। पुत्रांश्च शिष्यांश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः। इत्थं विमन्युरनुशिष्यादतज्ञान न योजयेत् कर्मसु कर्ममूढान्। कं योजयन् मनुजोऽर्थं लभेत निपातयन्नष्टदशं हि गर्ते। लोकः स्वयं श्रेयसि नष्टदष्टे योऽर्थान् समीहेत निकामे कामः। अन्योन्यवैरः सुखलेशहेतो रनन्ति दुःखं च न वेद मूढः। कस्तं स्वयं तदभिज्ञो विपश्चित् अविद्यायामन्तरे वर्तमानं। दृष्ट्वा पुनस्तं सघृणः कुबुद्धिं प्रयोजयेदुत्पथगं यथान्धं। गुरुर्न सः स्यात् स्वजनो न सः स्यात् पिता न सः स्यात् जननी न सा स्यात्। दैवं न तत् स्यान्न पतिश्च सा स्यान् न मोचयेद्यः समुपेति मृत्युम्। इदं शरीरं मम दुर्विभाव्यं सत्त्वं हि मे हृदयं यत्र धर्मः। पृष्ठे कृतो मे यद्धर्म आरात् अतो हि मां रसभं प्राहुरार्याः। तस्माद् भवन्तो हृदयेन जाताः सर्वे महीयान् सममं सनाभम्। अक्लिष्टबुद्ध्या भरतं भजध्वं शुश्रूषणं तद्भरणं प्रजानाम्। भूतेषु विरुद्ध्युदुत्तमाये सरीसृपास्तेषु सबोधनिष्ठाः। तथो मनुष्याः प्रमथास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये। देवासुरोभ्यो मघवत्प्रधाना दक्षादयो ब्रह्मसुतास्तु तेषां। भवः परः सोऽथ विरिञ्च वीर्यः समत्परोऽहं तुजदेवदेवः। न ब्राह्मणैस्तुलीभूतमन्यत् पश्यामि विप्राः किमितः परं तु। यस्मिन् रविः प्रहुतं श्रद्धयाः मस्नामि कामं न तथाग्निहोत्रे।
धृतातनूरुसती मे पुराणी येनेह सत्त्वं परमं पवित्रं शमोदमः सत्यमनुग्रहश्च तपस्तितिच्छानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गाप्यवर्गाधिपते न किञ्चित् येषां किमु स्यादितरेण तेषाम् अकिञ्चनानां मयि भक्तिभाजाम् सर्वाणि मध्यश्रतया भवद्भिश्चराणि भूतानि सुता ध्रुवाणि सम्भावितव्यानि पदे पदे वो विविक्तदृग्भिस्तदुदाहरणं मे मनोवचोद्रक्करणे हि तस्य साक्षात्कृतं मे परिवर्हणं हि विनापमान्येन महाविमोहात् कृतान्तपाषाण्य विमुक्तुमीशेत्। श्रीशुक उवाच एवमनुशास्यात्मजान् स्वयमनुशिष्टानपि लोकानुशासनार्थं महानुभावः परं श्रुहद्भगवान् रसभापदेश उपशमशीलानामुपरतकर्मणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्य धर्ममुपशिक्षमाणः स्वतनयशतज्येष्ठं परमभागवतं भगवज्जनपरायणं भरतं धरणिपालनायाविषिच्य स्वयं भवन एवोर्वरित शरीरमात्रपरिग्रह उन्मत्त इव गगनपरिधानः प्रकीर्णकेश आत्मन्यारोपिता हवनीयो ब्रह्मावर्तात् प्रवव्राज जडान्धमूकबधिरपिशाचोन्मादकवदवधूतवेषो विभास्यमाणोऽपि जनानाम गृहीतमौनव्रतस्तूष्णीं बभूव तत्र तत्र पुरग्रामा करखेटवाट खरवट शिविर ब्रजघोष सार्थगिरिवनाश्रमादिस्वनुपथमवने चरापसदैः परिभूयमानो मक्षिकाभिरिव वनगजस्तर्जन्ताडिनावमेहन् स्थिवनग्रावसकद्रजः प्रक्षेपपोतिवात दुरुक्तैस्तदविगणयन्नेवासत्संस्थान एतस्मिन् देहोपलक्षणे सदपदेश उभयानुभवस्वरूपेण स्वमहिमावस्थानेन समारोपिताहं ममाभिमानत्वादविखण्डितमनाः पृथ्वीमेकचरः परिबभ्राम अतिसुकुमारकरचरणोरः स्थलविपुलवाहवंश गलवदनाद्यवयवविन्यासः प्रकृतिसुन्दरस्वभावहाससुमुखो नवनलिनदलायमानशशर तारारुणायतनयनरुचिरः सदृश सुभग कपोलकर्णकण्ठनासो विगूढस्मितवदनमहोत्सवेन पुरवनितानां मनसि कुसुमसरासनमुपदधानः परागवलम्बमानकुटिलजटिलकपिशकेशभूरिभारोवधूत मलिननिजशरीरेण ग्रहगृहीत इवादृश्यत यर्हि भावस भगवान् लोकमिमं योगस्याद्धा प्रतीपमिवाचक्षाडस्तत्प्रतिक्रियाकर्म बिभस्सितमिति ब्रजमाजगरमास्थितः शयान एवास्नाति पिबति खादत्यवमेहति हदति स्म चेष्टमान उच्चरित आदिग्धोद्देशः तस्य यः पुरीश सुरभि सौगन्ध्यवायुस्तं देशं दशयोजनं समन्तात् सुरभिं चकार एवं गोमृगकाकचर्यया व्रजस्तिष्ठन्नासीनः शयानः काकमृगगोचरितः पिबति खादत्यवमेहति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिर्ऋषभो विरतपरममहानन्दानुभव आत्मनि सर्वेषां भूतानामात्मभूते भगवति वासुदेव आत्मनो व्यवधानान्तरोदरभावेन सिद्धसमस्तार्थपरिपूर्णो योगैश्वर्याणि वैहाय समनोजवान्तर्धानपरकाय प्रवेशदूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृप
हृदयेनाभ्यनन्दत। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते पञ्चमोऽध्यायः। श्रीकृष्णार्पणमस्तु।